तत्र नाटकम् इति विषयः अस्ति। यः एव तस्य विषये किञ्चित् अहं लिखित्वा स्थापितवान् अस्मि। तद् एकवारं पठन्ति चेत् पर्याप्तं। तत्र ज्ञातव्यः विषयः कः इति संक्षेपेण अहं लिखित्वा गणे स्थापितवान्। तद् भवत्यः कृपया पश्यन्तु, अवगच्छन्तु। इदानीं कर्मधारय समासविषये महोदय, वृक्षपदितः फलं द्वितीया तत्पुरुष पंचमी तत्पुरुष? पंचमी वृक्षात् पतितः। वृक्षं पतितः वृक्षं पतितः इत्युक्ते वृक्षस्य उपरि कोऽपि पतितवान् स्यात्। वृक्षं पतितः पुरुषः इत्युक्ते அந்த மரத்து மேல யாராவது விழுந்திருக்கிறாங்கன்னு அர்த்தம். சித அதீத பதித கதக, these are all coming in Tvidiya Tatpurushaga. ஆம். That's why I am asking. விருக்ஷாத் பதித்தம் பலம், விருட்சத்திலிருந்து விருட்சம் பதித்தம் வானரம், அப்படி படில விருட்ச உபரி. த்விதியா வரும்போது அதை நோக்கின்னு அர்த்தம். பஞ்சமியிலிருந்து அதிலிருந்துன்னு அர்த்தம். துருவம் அபாயே அபாதானம், அதிலிருந்துன்னு அர்த்தம். ஃப்ரம் தேர், அது பஞ்சமி. அதை நோக்கி அப்படின்னா த்விதியா. அதான் கிராமத்தை நோக்கி போறார். கிராமம் கதக, கிராம கதக. பஞ்சமினா துருவம் அபாயே அபாதானம், அது அங்கிருந்து விலகின்னு அர்த்தம். அதுதான் பலம் வந்து அங்கிருந்து விலகிதானே வருது. அப்போ பஞ்சமியாத்தானே போடணும். அப்ப கிராமாத் கதக கூட கிராமாத் கதக, கிராமத்திலிருந்து போனவர், கிராமத்திலிருந்து போனவர். கிராமாத் ஆகதஹ, கிராமாத் கதஹ, ஏஷக கிராமாத் கதஹ, நகராத் கதக ராமன், கிராம கதஹ சொல்லலாம். किन्तु अग्रिम पदं किं भवति, कस्मिन् प्रसंगे एतस्य उपयोगः भवति, तद् अनुसृत्य अर्थः स्वीक्रियते। अस्तु, धन्यवादः महोदय। पुनः निरञ्जना वदामि। अधर्मः द्वयं, नञ् तत्पुरुषः नञ् बहुभिः द्वयमपि उपयोगं भवितुम् अर्हति। न विद्यते धर्मः अधर्मः, धर्मस्य विरुद्धम् अधर्मः। परीक्षा मध्ये एकपदं द्वयमपि लिखितं प्रायेण அந்த மாதிரி டவுட்ஃபுல்லா இருக்கிறது கேட்க மாட்டாங்க. तदापि कदाचित् तादृशः प्रश्नः भवति चेत् उभयरीत्यापि लेखितुं शक्नुमः। एकसन्देहं महोदय, परोपकारः उपपद समासः तने? उपकारः इति उपकारं करोति इति उपकारः न भवति। परोपकारः अदु परेषां निमित्तं, उपकारः। धन्यवादः। उपकारकः इति अन्यपदमस्ति। तद् श्रवणमात्रेण एवं भवितुम् अर्हति वा इति सन्देहः भवति, तद् स्वाभाविकं। किन्तु तत्र परेषां निमित्तम् उपकारः, மற்றவர்களுக்காக उपकारं செய்யும், परोपकारः। अस्तु, अहं पाठं प्रति गच्छामि। धन्यवादः। कर्मधारय समासः। कर्मधारय समासः समानाधिकरण कर्मधारयः। सामान्यतया तद् विशेषणं पूर्वपदं भवति। उन्नतः वृक्षः पूर्वपद विशेषणं भवति।
उत्तरपदं नामपदं भवति तदेव प्रायेण कर्म किन्तु समानविभक्त्यन्तं प्रायेण प्रथमा विभक्त्यन्तं भवति तदेव कर्मधारयस्य विशेषः अत्र ग्रामं गतः इति इदानीम् उक्तवन्तः ग्रामम् एकत्र अस्ति गमनकार्यम् अन्यस्य कार्यम् एवं भवति चेत् तद् तत्पुरुषः भवति किन्तु कर्मधारयति चेत् उन्नतः वृक्षः उभयपदमपि समानपदार्थं सूचयति अतः कर्मधारयः विशेषणं विशेष्य भावः उन्नतः वृक्षः उन्नतवृक्षः तत्र पूर्वपदं प्रातिपदिकं भवति सामान्यतया प्रातिपदिकं स्वीकृत्य उन्नतः वृक्षः उन्नतवृक्षः किन्तु कथने काचित् शैली अस्ति कीदृशी शैली इत्युक्ते उन्नतः च सः वृक्षः स उन्नतः च सः वृक्षः च एवं वयं तत्र सर्वनामपदस्य उपयोगं कृत्वा विग्रहवाक्यं वदामः चेदेव कर्मधारयस्य समासस्य पूर्णलक्षणं तत्र भवति नीलम् उत्पलं नीलोत्पलं नीलं च तत् उत्पलं च तत्र सर्वनामपदस्य उपयोगः आवश्यकः भवति सर्वनामपदम् इल्लेन सः असौ अयम् इयम् एतादृशपदानां प्रयोगः अस्माभिः निश्चयेन करणीयः अधुना इङ्ग कर्मधारयविषये अस्माभिः ज्ञातव्यः विषयः एवं कठिनं कार्यं तत्र कार्यं नपुंसकलिङ्गम् इति कारणेन कठिनं च तत् कार्यं च श्रेष्ठमानवः श्रेष्ठः च सः मानवः च बहुवचन एक उदाहरणं स्वीकुर्मः प्रियपुत्राः प्रियाः च ते पुत्राः च बहुवचनम् इति कारणेन सः इति स्थाने ते इत्यस्य प्रयोगः करणीयः एवं प्रयोगं कुर्मः चेदेव अर्थसहितं भवति प्रियपुत्राः प्रियाः च ते पुत्राः च अस्तु तत्र कर्मधारये समयः अस्तु कर्मधारये स्त्रीलिङ्ग प्रयोगः कथं भवति इति एकमात्र उदाहरणम् उक्त्वा अहं समापयामि इदानीं पश्यतु उन्नतः वृक्षः इति उन्नतवृक्षः उन्नतः सः वृक्षः च उन्नतः च सः वृक्षः च उन्नतवृक्षः तत्र प्रातिपदिकम् उन्नता इति उन्नता बालिका स्त्रीलिङ्गम् उन्नता बालिका अत्रापि पूर्वपदं पुल्लिङ्गवत् पुंवत् भावः इति वदामः पुल्लिङ्गवत् एव भवति उन्नता बालिका उन्नता च सा बालिका उन्नता बालिका न भवति उन्नत बालिका चतुरा नारी चतुरा च सा नारी च चतुर नारी चतुरा नारी नास्ति चतुर पूर्वपदं
पुल्लिङ्गवत् रूपं प्राप्नोति अतः चतुरनारी विग्रहवाक्यं कथं भवति चतुरा नारी एव नारी विशेषणं चतुरा पुरुषः चतुरः पुरुषः बालकः चतुरः बालकः बालिका चतुरा बालिका चतुरा बालिका चतुरा च सा बालिका च चतुर बालिका एवं बुद्धिमती छात्रा இப்ப பகினி கேட்டாங்க ஓ நல்ல கேள்வி கேட்கிறாங்க அவங்க எப்படி சொல்றாங்க புத்திமதி छात्रा बुद्धिमत् छात्रा बुद्धिमत् छात्रा एषा भगिनी एवं वक्तुं शक्नुमः अनन्तरं कर्मधारये महत् शब्दस्य विषये अपि किञ्चित् वयं श्रद्धया पश्यामः महत् इति शब्दः आत्वं प्राप्नोति लिङ्गत्रयेऽपि उदाहरणं दत्वा अहं समापयामि महत् भारतं तत्र आत्वं प्राप्य महाभारतं महत् भारतम् एव न आगच्छति महाभारतम् इति बहुत्र वयं श्रुतवन्तः उपयोगमपि कृतवन्तः अतः महाभारतं महत् काव्यं महाकाव्यं लिङ्गत्रये अपि अहम् उक्तवान् खलु पुल्लिङ्गविषयं पश्यामः महान् कविः महाकविः महान् महत् शब्दस्य पुल्लिङ्गविशेषणं महान् महान् कविः महाकविः एवं अत्र आत्वम् आगच्छति महान् आत्मा महात्मा एक स्त्रीलिंग उदाहरणं स्वीकृत्य पश्यामः महती देवी महादेवी विग्रहवाक्यं महती देवी एवं महत् शब्दस्य विषये अत्र किञ्चित् सूक्ष्मतया वयं उदाहरणानि पश्यामः तदनुगुणं लिखामः महत् इति शब्दस्य आत्वं भवति त्रिलिङ्गे अपि इति उदाहरणसहितम् इदानीं दृष्टवन्तः आवश्यकं चेत् अग्रिमवर्गे अपि एतस्य अनुवर्तनं कुर्मः इदानीं महोदयः अन्यविषयान् स्वीकृत्य पाठिष्यति नमस्ते महोदय धन्यवादः नमस्ते नमस्ते महोदय एकं शङ्का अस्ति बुद्धिमती च सा छात्रा च एतत् किं भवति बुद्धिमत् छात्रा बुद्धिमत् धन्यवादः महोदय भगिनी बुद्धिमत् छात्रा एतादृशम् उत्तमं प्रश्नं पृष्टवती बुद्धिमत् छात्रा अस्तु धन्यवादः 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 जी बालसुब्रमण्यन जी नमस्कारः महोदय धन्यवादः च इदानीम् अग्रे सरामः नमः सर्वेभ्यः श्रीगुरुभ्यो नमः ह्यः वयं दृष्टवन्तः सुभाषितचतुष्टयम् अनन्तरं काव्यकथायाः एकम् अंशम् सर्वे स्मरन्ति इति मन्ये इदानीं वयं स्क्रीन् शेर् करोमि तदनन्तरं दृश्यते वा स्क्रीन् न महोदय न इदानीं प्रयत्नं कुर्वन् अस्मि एकनिमिषं न दृश्यते न दृश्यते
अनन्तरं स्क्रीन् शेर् प्रयत्नं करोमि। स्क्रीन् शेर् इदानीं श्रूयते किल? आं महोदय अस्तु अस्तु, इदानीम् अग्रे सरामः। अद्य यथा शक्ति सुभाषितचतुष्कं पश्यामः, अनन्तरं काव्यकथायामपि अन्यद् अंशं पश्यामः। तदनन्तरं यदि समयः अस्ति चेत् अन्वयक्रमम् अपि एकस्य श्लोकस्य पश्यामः इति मम अभिप्रायः। इदानीं पञ्चमं सुभाषितं प्रति गच्छामः। तत्तु तृतीयपाठे अस्ति। सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि चेदेऽपि चन्दनतरुः सुरभयति मुखं कुठारस्य। एकवारम् अपि। सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि चेदेऽपि चन्दनतरुः सुरभयति मुखं कुठारस्य। तत्र पदविभागं भवति। सुजनः न याति विकृतिं परहितनिरतः विनाशकाले अपि चेदे अपि चन्दनतरुः सुरभयति मुखं कुठारस्य इति। अन्वयं पश्यामः। परहितनिरतः सुजनः, परोपकारे मग्नः सुजनः, विनाशकाले अपि यथा तेषां विनाशं सन्निहितः, नाशसमये अपि विकृतिं, विकृतिः इत्युक्ते विकारः, विकृतिम् इत्युक्ते स्वभावे परिवर्तनं, तेषां स्वभावे परिवर्तनं न याति, न प्राप्नोति। चन्दनतरुः, चन्दनवृक्षः, छेदे अपि, छेदने कृते अपि, खण्डितं कृतमपि, छेदनकरणं कः भवति? कुठारः भवति, परशुः भवति। कुठारस्य अथवा परशोः मुखम्, अग्रभागं यद् वृक्षस्य छेदनं करोति तं सुरभयति, सुगन्धयुक्तं करोति। इत्युक्ते किं? सुजनः सर्वदा सद्वृत्तयः भवन्ति। तेषां विनाशं भवति चेदपि तदापि ते स्वभावे परिवर्तनं न प्राप्नुवन्ति। इत्युक्ते तात्पर्यं किं? लोके साधारणतया मनुष्याः तेषां स्वं कष्टम् उद्दिश्य मनोभावे परिवर्तनं यान्ति। यदि ते सन्तोषेण भवन्ति तदा सर्वेषाम् उपकारं किञ्चिद्वा कुर्वन्ति। अन्यथा यदा तेषां कष्टं भवति, तेषां नाशं भवति, तत्र ते मनोविकारं यान्ति। ते मनस्य स्वभावः परिवर्तयन्ति। परन्तु सज्जनाः तादृशाः नास्ति इत्येव श्लोकस्य सुभाषितस्य अभिप्रायः। सज्जनाः सर्वदा एकमनोवृत्तिरेव, एकस्वभावेन वर्तन्ते इत्येव सुभाषितस्य अर्थः। अत्र अलङ्कारविशेषणमपि एकवारं पश्यामः।
पङ्क्त्यां किम् उक्तं? सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि इति एकं साधारण तत्त्वं कथ्यते। सुजनाः सर्वदा एकस्वभावेन वर्तन्ते इति। तस्य विशेषरूपेण तस्य स्पष्टीकरणं द्वितीयपङ्क्त्यां भवति। द्वितीयपङ्क्त्यां किम् अस्ति? छेदेऽपि चन्दनतरुः सुरभयति कुटारस्य मुखम् इति। तथा एवं अर्थान्तरन्यास इति अलङ्कारः भवति, भवन्तः सर्वे जानन्ति एव। तस्य एतत् उदाहरणं भवितुमर्हति। अग्रिमः श्लोकः। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणन्न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणन्न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। अत्र व्यङ्ग्यरूपेण कविः वदति साहित्य संगीत कला एतेषां ज्ञानम् एतेषाम् अनुभवं च जीवने अति आवश्यकम् इति। ते एव जीवनं सार्थकं कुर्वन्ति इति। तत्र पदविभागं पश्यामः। साहित्यसङ्गीतकलाविहीनः इति एकं समस्तपदं। साक्षात् पशुः पुच्छविषाणहीनः समस्तपदं पुनः। तृणं न खादन् अपि तत्र सन्धि विच्छेदः भवति। जीवमानः तत् भागधेयं तत्रापि सन्धिः भवति। तत् भागधेयं परमं पशूनाम् इति। अन्वयम् अन्वयार्थं च पश्यामः। साहित्यसङ्गीतकलाविहीनः नरः इति योजयामः, मनुष्यः। येषां मनुष्याणां काव्यसङ्गीतशिल्पशास्त्रस्य वा ज्ञानं किमपि नास्ति, ते मनुष्याः पुच्छविषाणहीनः, வாலு கொம்பு இல்லாத பசுக்கள் மிருகங்கள் தான் அப்படின்னு. லாங்கூல ஸ்ருங்காபியாம் ரஹிதः சாக்ஷாத் பசுः तत्त्वतः ते पशुः एव, पशु जीवनमेव कुर्वन्ति, जीवन्ति इति। तृणं न खादन्नपि, तृणम् इत्युक्ते घासः, तृणं ते न खादन्ति परन्तु जीवमानः, तृणं न खादन्नपि जीवमानः, तेषां जीवनार्थं तृणस्य आवश्यकं न भवति। कविः व्यङ्ग्यरूपेण वदति तत् पशूनां परमं भागधेयम् इति। किम् इत्युक्ते यदि मनुष्याः अपि तृणं खादन्ति चेत् पशूनां तृणं न उपलभ्यते इति व्यङ्ग्यरूपेण वदन्ति। तात्पर्यं तु एतदेव, मनुष्याणां जीवने साहित्य संगीत कला आदि क्षेत्रेषु ज्ञानं भवितव्यम् इत्येव कवेः आशयः। तात्पर्यं यदत्र दत्तं पुस्तके तदपि एकवारं पठामः। गद्यात्मकं पद्यात्मकं च काव्यं विचारप्रधानं शास्त्रं च साहित्यशब्देन विवक्षितं। साहित्य इत्युक्ते किम् इति वदति।
साहित्येन ज्ञानम् अभिवर्धते, संगीतेन शिल्पेन आनन्दसन्तोषः भवति। तो ज्ञानमपि आवश्यकं जीवने, आनन्द अनुभवमपि आवश्यकम्। येषु त्रिषु एकस्य वा ज्ञानं मानवस्य आवश्यकम्। त्रयाणां मध्ये एकस्य वा अवश्यमेव ज्ञानं भवेत्। एकस्मिन् अपि विषये ज्ञानं यस्य उत्साहः न भवति सः पशुः एव। पशोः पुच्छं शृङ्गे शृङ्गद्वयं च भवन्ति, एतस्य मनुष्यत्व तु तानि न सन्ति इत्येव भेदः। अपरोपि भेदः अस्ति यत् एषः तृणं न खादति, एषः मनुष्यः तृणं न खादति, पशवः तृणं खादन्ति, किन्तु एतत् पशूनां परमं भाग्यमेव इति व्यङ्ग्यरूपेण रसयुक्तरूपेण कविः वदति। अन्यथा पशूनां तृणमेव दुर्लभं स्यात् इति। तत्र अन्य सुभाषितद्वयमपि मम अभिप्रायः सर्वे एकवारं प्रतिदिनं सर्वेषां सुभाषितानाम् अध्ययनं कुर्वन्तु, तदा एव स्मरणे तिष्ठति। कण्ठस्थीकरणं स्वयमेव भवति पठनेन। सप्तमं सुभाषितं गङ्गापापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैत्यं च घ्नन्ति सन्तो महायशाः। गङ्गापापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैत्यं च घ्नन्ति सन्तो महायशाः। पदविभागः सरलमेव। गंगा तापं पापं शशि तापं दैन्यं कल्पतरुः तथा, तत्रैव सन्धिविभाजनं करणीयं। पापं तापं च दैत्यं च घ्नन्ति विनाशं करोति इति अर्थः। सन्तः महायशाः, तत्र अन्वयमपि सुलभमेव। गंगा पापं हन्ति, गंगा पापं नाशयति, गंगा स्नानं पापं नाशयति। शशि तापं नाशयति, चंद्रमा तापम् इत्युक्ते उष्णं शामयति। कल्पतरुः इत्युक्ते देववृक्षः, देवतरुः कल्पतरुः। दैत्यं हन्ति इत्युक्ते दैत्यं दीनतां नाशयति। महाशयाः सन्तः तापं पापं तापन्त दैन्यं च दैन्यं च दैत्य वा दैन्यं सेकेंड लाइन दैन्यं दीनतायाः स्वभावः, दीनस्य स्वभावः दैन्यं, दीनता अपि वक्तुं शक्नुमः। दैन्यं च हन्ति। महायशाः तेषां संगतिः, सन्तानां संगतिः, सज्जनानां संगतिः तु त्रयाणामेव नाशं करोति। यदि पापस्य करणीयं पृथक् रूपेण करणीयं तु गङ्गास्नानम् आवश्यकं, तापस्य कृते चन्द्रमा आवश्यकं, दैन्यशमनाय कल्पतरुः आवश्यकं। परन्तु सन्तः तेषां संगतिः, तेषाम् आशीर्वचनं तु सर्वं नाशयन्ति। पापं तापं दैन्यं च एकत्र नाशयन्ति। घ्नन्ति इत्युक्ते तत्तु बहुवचनरूपं हन् धातोः। हन्ति इति एकवचनं। गंगा पापं हन्ति, शशि तापं हन्ति, कल्पतरुः दैन्यं हन्ति। घ्नन्ति इति सर्वेषां सन्तः
महाशयाः इति बहुवचनं तदर्थं पापं तापं दैन्यं च घ्नन्ति नाशयति इति अर्थम् अतः अग्रिमः महोदय भीमं वनम् अस्तु महोदय वदतु जि एकः संशयः महाशयाः क्षम्यतां महायशाः शुद्धं वा महाशयाः इति पुस्तके दत्तं महायशाः इत्युक्ते कीर्तिमन्तः लोकः इति भवति महाशयाः इत्युक्ते महापुरुषाः सन्तः येषाम् आशयः महान् अस्ति आशयाः महान्तः अस्ति इति महाशयाः इत्येव दत्तं महायशाः इत्युक्ते कीर्तिमन्तः इति भवितुमर्हति महाशयाः जी श्रूयते किल धन्यवादः धन्यवादः जी तत्र अग्रिमं पश्यामः भीमं वनं भवति तस्य पुरं प्रधानं सर्वो जनः सुजनताम् उपयाति तस्य कृत्स्नस्य च भूर्भवति सन्निधि रत्नपूर्णा यस्यास्ति पूर्वसुकृतं विपुलं नरस्य भीमं वनं भवति तस्य पुरं प्रधानं सर्वो जनः सुजनताम् उपयाति तस्य कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा यस्यास्ति पूर्वसुकृतं विपुलं नरस्य इति पुण्यस्य फलं यदि एतस्मिन् जन्मनि पुण्यं कुर्मः चेत् तस्य फलं अन्येषु जन्मसु अपि भवितुमर्हति अन्यासु जन्मसु अपि भवितुमर्हति इति पुण्यस्य फलं किम् इति वदति श्लोकः भीमं वनं भवति तस्य पुरं प्रधानम् अन्वयः सुलभ पदविभागः सुलभमेव सर्वः जनः सुजनताम् उपयाति तस्य कृत्स्ना च भूर्भवति इति अस्ति भूः भवति भूमिः भवति सन्निधिरत्नपूर्णा यस्य अस्ति पूर्वसुकृतं विपुलं नरस्य इति अर्थं पश्यामः यस्य नरस्य अन्वय क्रमं यस्य नरस्य विपुलं पूर्वकृतम् अस्ति विपुलम् इत्युक्ते विस्तृतं मनुष्यस्य यः मनुष्यः पूर्वसुकृतं प्राप्तवान् पूर्वजन्मसु सुकृतं कृतवान् विपुलं सुकृतम् इत्युक्ते विशालं बृहत् विस्तृतम् इति अर्थः सुकृतम् अस्ति तस्य भीमं वनं भीमम् इत्युक्ते भयङ्करं वनं प्रधानं पुरं भवति मुख्य नगरसदृशं भवति इत्येव वनं तु भयङ्करस्थानं परन्तु नगरं तु उत्तमः भवति पत्तनं भवति पट्टणम् इति वदामः किल पत्तनं भवति सर्वः जनः तस्य सुजनताम् उपयाति सुजनताम् इत्युक्ते सुजनस्य व्यवहारः सद्व्यवहारः तेषां प्रति तेषां मनुष्याणां प्रति सर्वे जनाः सुजनताम् उपयान्ति ते सद्व्यवहारं कुर्वन्ति कृत्स्ना भूः इत्युक्ते समग्रा भूमिः पूर्णा भूमिः सन्निधि रत्नपूर्णा
इत्युक्ते रत्नैः युक्ता सम्पूर्ण रत्नैः इत्युक्ते सम्पदा युक्ता वेल्ति भवति तेषां यत्किमपि सम्पदस्ति लोकेऽस्मिन् तत् सर्वं प्राप्नुवन्ति ते प्राप्नुवन्ति इत्येव अर्थः तस्य तात्पर्यं यत् पुस्तके दत्तं तदपि एकवारं पठामः यः मनुष्यः पूर्वस्मिन् जन्मनि अनेकानि सुकृतानि पुण्यकर्माणि सुकृतं पुण्यकर्मं कुकृतं पापं कृतवान् यः मनुष्यः तादृशं विपुलं सुकृतं कृतवान् सः अस्मिन् जन्मनि सर्वत्र सुखमेव प्राप्नोति सुखमेव अनुभवति नास्ति अत्र संशयः नास्ति तादृशः पुण्यवान् घोरं वनं प्रविशति चेदपि तद्वनं पत्तनमिव नगरमिव सर्वसौलभ्यदायकं भवति सुलभतया तत्र जीवितुं शक्यते अपि च ये तं पश्यन्ति ये जनाः तं मनुष्यं पश्यन्ति पुण्यवन्तं पश्यन्ति ते सर्वे अपि तस्य विषये मृदु व्यवहरन्ति सद्व्यवहारं कुर्वन्ति किं बहुना किं च समग्रा भूमिः सर्वा भूमिः एव तस्य विषये सम्पद्युक्ता रत्नयुक्ता च भवति भूमिः तं सर्वविध सम्पत् ददाति इत्येव तात्पर्यः इत्युक्ते यदि एकजन्मसु पुण्यं कुर्मः तस्य उपकारं तस्य फलम् अन्यजन्मसु अपि प्राप्तुं शक्नुमः इति अतः पुण्यमेव करणीयं सुकृतमेव करणीयम् इति सुजनतां अर्थं सुजनताम् इत्युक्ते सुजनस्य भावं सद्व्यवहारः क्षम्यतां विपुलं विपुलं पुनः विपुलं इत्युक्ते विशालं विस्तृतम् अर्थम् अधिकम् ओके अधिकं धन्यवादः महत् उत्तमं धन्यवादः अस्तु जि तत्र सुभाषितम् अत्र स्थगयामः अनन्तरं काव्यकथां प्रति गच्छामः तत्र पत्तनमिव अर्थं किमस्ति पट्टणம்னா நம்ம கோவை पट्टणं चेन्नै पट्टणं சொல்றாங்க नगरमिव वने किं भवति वने भयंकर मृगाः सन्ति वनं भयंकरं भवति तत्र जीवनं बहु कष्टं भवति तदा एव रामाय वनवासं विहितं वनं भयंकर स्थानं नगरं तु सुलभतया सर्वं प्राप्नुवन्ति नगरे तु वयं तदापि अत्र पत्तनम् अत्र नगरं ता तदेव पत्तनम् इति मूलशब्दम् एव पट्टणम् इति अभवत् पत्तनम् इन् संस्कृत पत्तनम् इत्यस्य अर्थं नगरम् इत्येव पत्तनम् ओके कुत्रापि पत्तनम् इत्यस्य पोर्ट् सिटी तुरैमुखम् इत्यपि अर्थः भवति अत्र तु नगरम् इत्येव shouldn't we use the ta no अत्र मूलशब्दं पत्तनमेव நம்ம வந்து அது அப்புறமா அதுல இருந்து வந்து see some words are taken as such from Sanskrit or other languages some words are taken with some modification okay okay पट्टणम् इति पत्तनम् इति शब्दस्य तद्भवरूपम् इति मन्ये पत्तनम् इति रूपं कुत्र कुत्र இப்ப ராத்திரி அப்படின்னு இருக்கு ராத்திரி வந்து அப்படியே தமிழ் எடுத்துட்டு இருக்கோம் ராத்திரின்னு ஆமா இல்லையா
ஆமா சில இல்லதான் இப்போ வந்து சிலது வந்து அப்படியே எடுத்துக்கலாம். இப்போ நீங்க மற்ற பாஷையில இதுமே பார்த்தா இருக்கு. இப்போ ஹிந்தி பாஷையில் பார்த்தீங்கன்னா இப்போ க்ஷேத்திரம் அப்படின்னா என்ன அர்த்தம்? சம்ஸ்கிருதத்துல வயல் அப்படின்னு ஒரு அர்த்தம் இருக்கு. ஹிந்தி பாஷாயாம் खेत इति अस्ति. ஆமா ஸோ அந்த வேர்ட் அந்த லெட்டர் மாறுறது, பட் மீனிங் இஸ் சேம். இட் மீன்ஸ் அ ஃபீல்ட். अस्तु जी, अस्तु धन्यवादः धन्यवादः जी. इदानीं ह्यः काव्यकथायां किं दृष्टवन्तः? हिमवान्, तस्य विषये हिमवान् हिमाचलः देवता स्वरूपी अचलः, तस्य कुमारी पार्वती. अत्र लोके तारकासुरः इति सर्वविध अधर्मान् सर्वविध अन्यायकार्यान् कुर्वन् अस्ति. तत्र तस्य नाशाय सर्वे ब्रह्माण्डं प्रति गच्छन्ति. ते ब्रह्माण्डं निवेदनं कुर्वन्ति. किं एषः तारकासुरः बहु पीडां करोति, सर्वेषां बहु पीडां करोति, भवता अनुग्रहं करणीयम् इति. ब्रह्मदेवः किम् उक्तवान्? सः अहं जानामि, परन्तु अहमेव पूर्वं तस्मै वरं दत्तवान्. इदानीं तस्य नाशनं मया न कर्तुं शक्यते. शिवपार्वत्योः पुत्रः एव तस्य नाशनं कर्तुं समर्थः इति. इदानीं सः तु शिवः तु तपसि निरतः निमग्नः अस्ति, लग्नः अस्ति. भवन्तः पार्वत्यां प्रति तस्य मनसि विकारम् उत्पन्नयतु इति. तदा इन्द्रः किं करोति? तस्मिन् तत् कार्यं कर्तुं मन्मथः एव समर्थः इति इन्द्रः निश्चयं कृत्वा मन्मथं स्मरति. तदा मन्मथः तत्र आगच्छति इति द्वितीय अंशः आरभ्यते. द्वितीयपुस्तके अस्ति काव्यकथायाः भागः. इन्द्रेण स्मृतः मन्मथः इन्द्रसमीपम् आगतवान्. तेन सह तस्य पत्नी रतिः अपि आगता. मन्मथः करेण धनुः धृतवान्. तत् धनुः पुष्पैः निर्मितं. मन्मथः देवेन्द्रं नमस्कृतवान्. उक्तवान् च, प्रभो, किमर्थं मां भवान् स्मृतवान्? आज्ञापयतु, आज्ञां ददातु इति. अहं पठित्वा गच्छामि. यदि सन्देहः कुत्रापि अस्ति, अन्ते वा मध्ये वा भवद्भिः प्रष्टुं शक्यते. इन्द्रः सन्तुष्टः अभवत्. सः लोककल्याणार्थं हरस्य पार्वत्याः च विवाहः कर्तव्यः अस्ति. हरः तपसि निमग्नः इत्युक्ते इम्मर्स्ड् इन् तपத்தில் மூழ்கியிருக்கிறார். तस्य मनः आकर्षणीयम्. इदं कार्यं त्वया कर्तव्यम्. त्वमेव एतत् कार्यं कर्तुं शक्यते इति उक्तवान्. ततः मन्मथः वसन्तेन सह, तस्य मित्रं वसन्तः, तेन सह ईश्वरस्य तपोवनं गतवान्. वसन्तस्य प्रभावेण, वसन्तः ऋतोः नाम वसन्त ऋतु वयं सर्वे जानीमः. तस्य प्रभावेण अकाले अपि वसन्त ऋतु प्रभावः जातः. मलयमारुतः अवहत्. अशोकादि वृक्षेषु पुष्पाणि उत्पन्नानि. एवं सर्वत्र ऋतुप्रभावः आसीत्. एतत् ऋतुप्रभावं तु
प्रेमजनकः प्रीतिजनकः मनुष्याणां मनसि प्रीतिं जनयति इति कारणात् वसन्तः तादृशं कार्यं कृतवान्। तथापि जितेन्द्रियः हरः न विचलितः, तस्य मनसि विकारं न अभवत्। तं दृष्ट्वा भीतः मन्मथः चापं त्यक्तवान्, धनुं पातयितवान्। ततः पार्वती पूजाद्रव्याणि गृहीत्वा तत्र आगतवती। पार्वती शिवस्य तपसि साहाय्यं कर्तुं नियुक्ता अस्ति। सः तत्र आगच्छति, तदा ईश्वरम् अपि नमस्कृतवती। ईश्वरः अनन्यभाजं पतिम् आप्नुहि इति तम् आशीर्वचनं दत्तवान्। ईश्वरेण अनुगृहीतां पार्वतीं दृष्ट्वा मन्मथः पुनः धैर्यं प्राप्तवान्, तस्य पुनः धैर्यम् अभवत्। ततः अयमेव युक्तः कालः, अयमेव सम्यक् कालः इति विचिन्त्य मन्मथः सम्मोहनास्त्रं धनुषि योजितवान्, शिवस्य मनसि विकारम् आनयेतुम्। तदा हरः किञ्चित् लुप्तधैर्यः अभवत्। तस्य एकाग्रचिन्तने भग्नम् अभवत्। चञ्चलः भूत्वा उमामुखे दृष्टिं प्रसारितवान्। उमां तदा एव सः दृष्टवान्। तादृशं परमेश्वरं दृष्ट्वा पार्वती रोमाञ्चिता बभूव, तस्य रोमहर्षः जायत। चकितः हरः चित्तविक्षोभस्य कारणं, चित्तभङ्गस्य कारणं, चिन्तनभङ्गस्य कारणम्, एकाग्रचिन्तनस्य भङ्गकारणं किम् इति विचिन्तितवान्। पार्श्वे अपश्यच्च। तत्र स्थितं मन्मथं वीक्ष्य हरः अतीव क्रुद्धः अभवत्। समीपे स्थिताः सर्वे अपि देवाः, ते सर्वे जानन्ति शिवस्य क्रोधः किं कर्तुम् अर्हति इति। ते विनीत प्रार्थनां कुर्वन्ति, प्रभो क्रोधं संहर इति प्रार्थितवन्तः। किन्तु तस्मिन्नेव समये ईश्वरः तृतीयं नेत्रं, ललाटनेत्रम् उद्घाटितवान्। तदा अग्निः बहिः स्फुरितः, अग्निना मदनः दग्धः, भस्मीभूतः च, तस्य भस्मः अभवत्। तपसः विघ्नः समुत्पन्नः इति, विघ्नः जातः इति तं प्रदेशम् एव परित्यज्य ईश्वरः तु अन्यत्र गतवान्। अत्र तपं कर्तुं न योग्यः, एतत् स्थानं न योग्यम् इति मत्वा पार्वती स्वकीयं सौन्दर्यं निष्फलम् इति मत्वा लज्जया निराशतया च प्रतिनिवृत्ता। पार्वती अपि लज्जिता अभवत्। तदनन्तरं प्रतिनिवृत्ता इत्युक्ते ततः गता। ईश्वरेण दग्धं मन्मथं दृष्ट्वा तस्य पत्नी रतिः मूर्छिता, किञ्चित् कालानन्तरं प्रबुद्धा। पुरतः भस्मराशिं वीक्ष्य सा बहु विलापं कृतवती, बहु क्रन्दनं कृतवती। ततः सा वसन्तम् उद्दिश्य वदति, वसन्त, मन्मथं विना कथम् अहं जीवामि? चितां सिद्धां कुरु, अहं देहत्यागं करिष्यामि इति उक्तवती। तदा आकाशे अशरीरवाणी श्रुता, रतिदेवी साहसं मा कुरु, तव पतिः ब्रह्मशापेन मृतः, शीघ्रमेव पुनः जीविष्यति इति। मरणचिन्तां त्यक्त्वा स्वशरीरं परिरक्ष इति।
वसन्तः अपि समाधानम् उक्तवान्। रतिः कथञ्चित् समाधानं प्राप्तवती। देहत्यागात् सा देहत्यागचिन्तनं त्यजति इत्येव द्वितीयकथांशस्य सारः। इदानीं समयः संशयः विंशति- एकं संशयं वदतु। मम अहं श्रीनिवासः சாகசம் இत्युक्ते இன் தமிழ் ஜெனரல் வி கால் சாகசம் பண்றதுன்னா ஒரு இது பண்றது ஏமாத்துறது சாகசம் பண்றதுன்னு சொல்லணும். இதுல அந்த அறற மாதிரி இப்ப பாசாங்கு பண்றது அவன் சாகசம் பண்றான் அப்படின்னு தமிழ்ல சொல்றோம் இல்லையா? இங்க வந்து தைரியம் இழத்தல், அதாவது லோபக தைரியம் லோபக அப்படிங்கிற மாதிரி சாகசம் மாகுரு தைரியத்தை இழக்காதே அப்படின்னு வருது இல்லையா? சாகசம் மாகுரு தைரியம் இழத்தலை செய்யாதே அப்படிங்கிற மாதிரி. ஆம் ஆம். டோன்ட் லூசிங் யுவர் கரேஜ் வருது. அங்க சாகசம்னா சாகசம் பண்றேன்னு வருது. இந்த நீங்க சொன்னீங்க தமிழ்ல வேற மீனிங்ல வருது, அப்படிதானா? வரலாமே அதுமே வரலாம். அது இங்க சாகசம் வந்து தைரியத்தை இழத்தல் இல்லையா? சாகசம்னா சாகசம் மாகுரு இல்ல, ஒரு அசட் தைரியம் அசட் சாகசம். இங்க வந்து என்னன்னா சும்மா அசட்தனமா இது பண்ணாத, அசட் தைரியம் வேண்டாம்ங்கிற அர்த்தத்துல சாகசம் இந்த இடத்துல நாட் இந்த இது தைரியம் புத்தி ஜனித்த தைரியம் கிடையாது. ஒரு வேகத்துல செய்யறோம் இல்லையா, ஒரு சில சமயம் ஒரு இம்பல்சிவா செய்யறோம்ல, ஆவேச தைரியம் அது பண்ணாத அப்படின்னா சாகசம்னா இங்கேயும் தைரியம் தான். பட் தைரியம் இன் நெகட்டிவ் சென்ஸ். அசட் தைரியம், அஜ்ஞாத விஷயம், என்ன பின்னாடி என்ன நடக்கும்னு தெரியாம நம்ம சில காரியத்தை ஈடுபடுறோம் இல்லையா, அதெல்லாம் வந்து சாகசம். अस्तु जी, इदानीम् अन्वयक्रमः द्रष्टुं समयः न, श्वः अन्वयक्रमः आरभामः इत्येव मम चिन्तनं। सर्वेषां धन्यवादः। यदि किमपि सन्देहः अस्ति चेत् वदतु। संशयमस्ति। निरञ्जना, मम नाम निरञ्जना। वदतु जी। कथा श्लोकः अस्ति किल, दिलीपः श्लोकः, दिलीपकथा अन्वयक्रमः रघुवंशस्य श्लोकाः तत्र मीनिङ्ग् अर्थः इंग्लिश और तमिळ संस्कृतेन एव लेखितव्यं वा इति भवत्याः प्रश्नः इति मन्ये। प्रतिपदार्थः इंग्लिश और तमिळ भाषायां लेखितुं शक्नुमः। यथा सम्भवं संस्कृते लेखितुं प्रयत्नं करोतु, अन्यथा कर्तुं शक्नुमः। तदा किं करणीयं, संस्कृते लेखनीयं चेत् तत्र कोशं दृष्ट्वा समानार्थपदानि ज्ञातव्यं किल। अमरकोशम् इति कोशः अस्ति, साधारणतया अन्यकोशेषु अपि संस्कृत पर्यायशब्दाः दत्ताः। अन्यथा अष्टाध्यायी.com इति एकः वेब्सैट् अस्ति, अष्टाध्यायी.com इति। अहं लिङ्क् स्थापयामि ग्रूप् मध्ये, गणमध्ये। तत्र बहुविधशब्दाः, पर्यायशब्दाः अपि दत्तं। तत्र कोशान्वेषः इति एकः भागः अस्ति। तत्र सर्वेषु कोशेषु चित्वा दत्तमस्ति। तत्र पर्यायशब्दाः इदानीं दृष्टं किल, विपुलम् इत्युक्ते महत्, विशालं, बृहत्, अनेक शब्दाः सन्ति। यदि न शक्यते चेत् इदानीं समयः अपि बहु न्यूनः एव अस्ति परीक्षायाः कृते।
इदानीं तु यदि शक्यते तु संस्कृते लिखतु, अन्यथा तमिळ् भाषाया इंग्लिश् भाषायां वा लिखतु। प्रतिपदार्थम् एकनिमिषं जि संस्कृते आङ्ग्लभाषायाम् अपि लेखितुं शक्यते। सुभाषितानि सर्वे संस्कृते एव अस्ति। एतदेव इंग्लिश् भाषया अथवा तमिळ् भाषया अस्ति। प्रतिपार्थः एव एव लेखितुं शक्यते। यदि न जानीमः चेत् किं कुर्मः, लेखितुं शक्यते। क्षम्यतां, परीक्षायां मध्ये अन्वयक्रमप्रश्नाः कथं भवितुम् अर्हति? श्लोकं दत्वा मॉडल क्वेश्चन पेपर प्राप्तं वा? तत्र श्लोकं दत्वा श्लोकस्य अन्वयार्थं तात्पर्यं समासम् एतेषु किमपि प्रष्टुं शक्यते। साधारणतया मम हस्ते एकं प्रश्नपत्रं प्राप्तम् इति मन्ये। तत्र किं पृष्टम् इत्युक्ते तत्र अन्वयं तात्पर्यं समासविशेषं लिखत इति। तत्र समासविशेषम् इत्युक्ते श्लोके समस्तपदाः सन्ति। अग्रिमवर्गे श्वः पश्यामः। समस्तपदानां विग्रहवाक्यं ते तस्य समासस्य नाम किं, प्रकारः किं, कः इति वक्तव्यं। पुस्तके एव सर्वं दत्तः अस्ति। एकवारं पठतु। यदि किमपि सन्देहः अस्ति चेत् वयं वर्गे चर्चां कुर्मः। परीक्षायां समयम् अल्पसमयमेव अस्ति खलु, अतः सर्वे समस्तपदं पदस्य विग्रहवाक्यं लिखितुं समयः न भविष्यति इति अहं मन्ये। सन्देहः नास्ति। यदि 40 श्लोकाः सन्ति, तेषां मध्ये एक श्लोकद्वयं लेखनीयं भविष्यति। अधिकाधिकं किं 6 वा 7 वा समासाः भवन्ति इत्येव मम श्लोकद्वयम् आगत्य। एकस्मिन् श्लोके तु 3 अथवा 4 एव भवन्ति समासपदाः। पश्यतु, बहूनि इत्युक्ते किं, प्रथमश्लोकं पश्यामः। तत्र किम् अस्ति? अथ प्रजानामधिपप्रभाते जाया प्रतिग्राहितगन्धमाल्यां। प्रजानामधिपः इति समस्तपदं नास्ति, तस्य जाया प्रतिग्राहितगन्धमाल्याम् इति एकं समस्तपदं। पीतप्रतिबद्धवत्साम् इति एकः, तदेव यशोदनः इति। एक प्रश्नम् एव सर्वे समस्तपदं लिखितुं शक्यते। शक्यते। इदानीं तु समयः पर्याप्तं भविष्यति इति मन्ये। किम् इत्युक्ते पूर्वं 80 अङ्कानां प्रश्नपत्रः आसीत्। इदानीं तु 50 அங்கானாம் एव भवति। 50 மார்க்ஸ் தான் क्वेश्चन पेपर உங்களுக்கு, 30 மார்க்ஸ் அசைன்மென்ட்ல போயிடுது, 20 மார்க் மௌகிக். சோ 50 மார்க்ஸ்க்கு எழுதுற மாதிரி தான் क्वेश्चंस கேட்பாங்க. 3 hours டைம் இருக்கு. நிச்சயமா பர்யாப்தம் சமயம் भविष्यति. அப்ப எல்லா சமஸ்தபதமும் எழுதணும் ஒரு அன்வய கிரமத்துல. அதுல இருக்கு அந்த ஸ்லோகம், நீங்க எடுத்துக்கிற ஸ்லோகத்துல என்ன சமாசம் இருக்கோ அதை எழுதணும். धन्यवादः। पूरा இந்த சப்த விவரணம் पूरा எழுத வேண்டாம். அதாவது இந்த என்ன சப்தம், இது வந்து அந்தம், சப்தத்திய அந்தம், லிங்கம், வச்சனம் சர்வம் ந லேகித்தவ்யம். இதை மட்டும் எழுதினா போறோம். சமாசம் என்ன கேட்டிருக்காங்களோ அது எழுதினா போறோம். உங்களுக்கு மோஸ்ட்லி அன்வய கிரமம் கேட்பாங்க,
அப்புறம் அன்வயார்த்தம் தாத்பரியம் அல்லது அன்வயார்த்தம் நீ எடுத்த உடனே அன்வயம் பண்ணிடலாம், பண்ணிட்டு அதுக்கு அர்த்தம் எழுதிடலாம், எழுதிட்டு சமாச விசேஷம் எழுதணும் இருக்கும். धन्यवादः। लेखनीयं वा प्रश्न चेत् लेखनीयं वा पृष्ठं चेदेव लेखनीयम् अथवा लेखनं नास्ति अथवा अन्यथा लेखनीयं नास्ति, परन्तु यदि भवती लेखिष्यति तत् भवत्याः बुद्धिप्रदर्शनं तत्रापि भवति, तदेव लेखितुं शक्यते। समयम् अनुसृत्य समयानुगुणं करोतु जि, एवं मम अभिप्रायः। समयः पर्याप्तः भविष्यति इति एव मम अभिप्रायः। மகோதய ஃபர்ஸ்ட் 5 லெசன்ல இருந்து தான் அன்வய கிரமா வருமா? அது பார்த்துட்டா போதுமா? அந்த இது எனக்கு தெரியாத விஷயம், தெரியாத விஷயத்த நான் சொல்லல. சரி, அப்படிதான் சொல்றா. சுபாஷிதமும் 6ஆவது பாடத்துல இருந்து அதான் கேட்க வந்தேன். இப்போ 6ஆவது பாடத்துல இருந்து படிச்சா போறோம் அப்படிங்கிறா. அது वरिष्ठाः नाளைக்கு भास्कर महोदयः अस्ति वा वर्गे इति न जानामि, तं पृष्ट्वा वयं जानीमः। अहमपि न जानामि, एतत्तु वदन्ति एव किल, वदन्तिना न பேசிக்கிறது தான். எனக்கு நிச்சயமா தெரியல. I have not seen any recorded restrictions or any specifications of that. नाளைக்கு भास्कर महोदय यदा वर्गे भविष्यति तदा पृच्छामः। महोदय जी वासना कः महोदय नाளைக்கு யார்கிட்ட கேட்கணும்? அது भास्करन् महोदयः अस्ति किल, वरिष्ठः, तं पृच्छामः। अस्तु, इदानीं समापयामः। क्षम्यतां वदतु जि। समस्त श्लोकानि सुभाषितानि च स्मरणं कर्तव्यं। सुभाषितानि यस्, सुभाषितं सुभाषितं पूरयते इत्येव प्रश्नः भवति। सुभाषितं करोतु, अन्वयक्रमश्लोकानि न करणीयम् इति नास्ति। श्लोकं करणीयम् इति नास्ति। श्लोकेषु अन्वयक्रमः, तत्र रघुवंशश्लोकाः दत्ताः किल, तेषां कण्ठस्थीकरणं न आवश्यकं परीक्षार्थम्। अन्वयरचना आवश्यकं किल, अन्वयरचना पठतु, एकवारं द्विवारं त्रिवारं पठति चेत् सर्वे मनसि आगच्छन्ति इति मम अभिप्रायः। सुभाषितानि, समस्त सुभाषितानि स्मरणं कर्तव्यं वा? सुभाषितानि यस्। तत्र एव सः महोदयः पृष्टवान्, तत्र श्वः यदा वर्गः भवति तत्र पूर्वमेव भास्कर महोदयं पृच्छतु, सः सम्यक् उत्तरं, समीचीनम् उत्तरं ददाति इति मन्ये। एक अन्य प्रश्नः अस्ति। अस्तु, तृतीयपाठे समस्तपाठे संस्कृतसाहित्यपरिचय च संस्कृतग्रन्थकारपरिचयः अस्ति इति पठितव्यम् अस्ति अथवा न आवश्यकम् इत्येव प्रश्नः। तदपि अग्रिमकक्ष्यायां भास्करन् महोदयं पृच्छामः। किमित्युक्ते अहं वदतु जि महोदय, एक மாடல் क्वेश्चन பேப்பர் டிஸ்கஸ் பண்ணுவேலா, லைக் டிஸ்கஸ் பண்ணுவேலா? செய்யலாம். we'll do that maybe in the last class. ஜி, நாளைக்கு கிளாஸ் எனக்கு அட்டெண்ட் பண்ண முடியாது. சாரோட ரெக்கார்டிங் அவைலபிளா இருக்குமா ஜி? எல்லாத்துக்கும் ரெக்கார்டிங் பண்றேன்னு சொல்லிட்டாங்க. அது பண்ணிருக்காங்க ஜி. அது எப்படி நம்ம சர்ச் பண்ணி எடுக்கிறது? அதுதான் இல்ல, அது வந்து அவங்க they will make it available to you once they get it ready. they will make it available to you. அது பிரச்சனை இல்ல. ஓகே. எனக்கு இன்னைக்கு கிளாஸ்ல முன்னாடி ரெக்கார்டிங் இருக்கும்னு சொல்றாங்க அவங்க, எனக்கு தெரியல.
அது அந்த அட்மின் ஜி சைடு இது வந்து ரெக்கார்ட் ஆயிட்டு இருக்கு ஜி. பட் நம்ம எப்படி அந்த ரெக்கார்டிங்க சர்ச் பண்ணி எடுக்கிறது, browse பண்ணி எடுக்கிறது அப்படி நம்ம எடுக்க கேக்குறேன் ஜி. முடியாது. அது அவங்களுடைய அது அந்த யார் சைன் இன் பண்ணிருக்காங்களோ அக்கௌண்ட்ல சம்ஸ்கிருத பாரதி அவங்களுடைய இதுக்கு ஓகே போகும், ஜி. அவங்களுடைய கிளவுட் இதுக்கு போகும், அவங்களுடைய ஜிமெயில் அக்கௌண்ட்ல எங்கேயாவது போய் சேரும் அது. ஸோ அதுல இருந்து எடுத்து அவங்க தே வில் போஸ்ட் இட் இன் யூடியூப் ஆர் சம்திங். தட்ஸ் வாட் ஐ ஓகே கெஸ். நாளைக்கு கேட்கலாம் ஜி, ஓகே ஜி. ஒன்றும் பிரச்சனை இல்லை. நீங்க நாளைக்கு இருக்க மாட்டீங்கன்னா ஓகே, எல்லா கிளாஸ்க்கும் நாளைக்கு ரெக்கார்டிங் அட்டென்ட் பண்ண தே வில் மேக் முடியாது ஜி. நான் நாளைக்கு எல்லா கிளாஸ்க்கும் ரெக்கார்டிங் தே வில் மேக் அவைலபிள்னு சொன்னாங்க. ஓகே ஓகே ஜி. அதான் ஜி லிங்க் கொடுப்பாங்க, லிங்க் கொடுத்தா நம்ம போய் அதுல கேட்டுக்கலாம். ஜென்ரல் மேபி ஜி. ஜூன்ல இருக்கும் லிங்க் கொடுத்து. ஆம் ஆம் ஜி, தன்யவாதம். க்ஷமிதம், இது அசைன்மெண்ட் எல்லாம் செக் பண்ணி வரல. அது வந்துரும் ஜி, இன் கோர்ஸ் ஆஃப் டைம் வந்துரும். எனக்கு அது தெரியல, அது ராஜபாளையம் தான் அனுப்பியிருக்கீங்க இல்லையா? ஆமா ஆமா. ஓகே, வந்துரும் ஜி, அனுப்பிடுவாங்க, ஒன்றும் பிரச்சனை இல்லை. அது சிந்தா மஸ்து. பத்திரலேಖனம் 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 एकवारं ஒரு தடவை சொல்லிட்டு ஸ்மராமः अवश्यं कुर्मः. श्वः वा परश्वः वा अवश्यं कुर्मः. अस्तु जी, इदानीं शान्तिमन्त्रं वदामः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. धन्यवादः महोदय. सर्वेभ्यो धन्यवादः. राम राम। धन्यवादः। धन्यवादः। महान् सन्तोषः। धन्यवादः। धन्यवादः। धन्यवादः जी, धन्यवादः। राम राम। पुनर्मिलामः अन्यविषयं। धन्यवादः। धन्यवादः महोदय। धन्यवादः जी, राम राम। पुनर्मिलामः। धन्यवादः जी, धन्यवादः। पुनर्मिलामः। राम राम।